श्री लक्ष्मी सहस्रे दशावतारस्तबकः एकविंशः दशस्वप्यवतारेषु देवो यद्रूप संप्लवात् साधयामास कार्याणि सतां तस्यै श्रियै नमः दशस्वप्यवतारेषु देवो यद्रूप संप्लवात् साधयामास कार्याणि सतां तस्यै श्रियै नमः इत्येवि त्वदालब्ध दयारसेन देवेन मात्स्यं वपुराश्रितेन आश्चर्यमष्ट श्रुतिरप्यनष्ट श्रुतित्वमापद्यत पद्मजन्मा भूयिष्ठां तव दृष्टिरेव कमले भूतिं चिरात् प्रोषिताम् भूयोऽप्यानयति क्षणादितिनृणां व्यन्तुं घृणावारिधिः देवस्तावक दृष्टिरूपमनघं मीनावतारे वहन् धात्रे दत्त सतां श्रियं श्रुतिमयीं दैत्यापनीतां पुनः स्वाहि श्रीरमृत सतामिति ननो त्वन्नामधेयाश्रया त्वद्दास्यं भजति श्रुतिस्वयमिति प्राप्तादर श्रीधर तां मग्नां पुनरुद्धरन् जलनिधौ पापार्णवात् उद्धरेत् त्वद्दास्यैकधनान् जनानिति रमे धैर्यं चरीकर्तिनः देवो देवि त्वय्यसौ दानवानां हन्ता हन्त अमन्दरागं दधौ यः धर्मं कौर्मं धारयन् त्वत्सहायः महातस्सोऽयं मन्दरागं दधार पुरसि सरसि जालये वहं स्वाम् शिरसि दिधीर्षुरिलां त्वदंशभूतम् स्वयमयम् अचिरात् पराहतारिः सहरिरुवाह वराह दिव्यदेहम् दैतेयेन बलात् अयोधिजठरम् देवी मही प्रापिता मातस्ते स्वश्रद्धावमेव यदगाति
एकोदरस्थानतः तस्मादेव कृतादरेण तरसा दामोदरेण स्वयं दध्रेसौ कुहना वराहवपुषा देवेन दंष्ट्राञ्चले पद्मे चक्रभृतो नृसिंहवपुषः प्रह्लाद संक्लेशन क्रूरा पुण्य हिरण्य देहदलना वेलाति वेलोदयः रोषाग्निः शमितस्त्वया बतपयो राश्येत शोष्योऽपि तती पुत्र्या शक्तिरुदेति कारणगता प्रहार्येण कार्येष्वपि शरण्यभूत श्रुतिरिन्दिरेयाम् हिरण्यवर्ण हरिणीमभाणीति स्वादिव्यसिंहस्य हिरण्यभेत्तुः निःशङ्कमङ्के रमसे कथं त्वम् अवनमेव सदा कलयन् गज व्यसनभङ्गकृत् अद्भुतकेसरी हरिणलक्षण दृष्टिरयं त्वयापि अबलयहम्ब गुणेन वशीकृतः हर्यक्षोऽयं हरिरिति वचः त्वस्य नाभूतपूर्वम् न प्रह्लादो अचयकरत नो हिरण्यगदत्वम् तस्मादस्मत् जननि परमम् विस्मयं ते विधातुम् नाथो पूर्वं किमिह जगृहे नारसिंहं शरीरम् तत्तादृक्ष हिरण्य दाननिरतौ भक्ताभिरक्षा कृते सत्कीर्तिं हरितां मुखे खलजन त्रासावहामाश्रितौ किञ्चोदञ्चति अनेक पापहरण क्रीडोचितालोकनौ देवि सौमि निथः समानचरितौ दिव्यौ युवां दम्पती वक्षस्थामपि वर्णितानुसृतये कृष्णाजिनेनावृणोति
devasvamiti varnayanti katichiti bhumau vayam tvindire bhavyam vamana rupametya bhagavan bhagyam harishyam balehe enam kartum agocharam shubhapusham tvadvikshitana iti varnitva marna vasute vahapapi gudham vakshasatehi nadhrita vantalina cheti kastrini dasyati padanyati yachate smai tasmat jagat trayatayata vivriddhiresham daityadetyahi kupratigrahamaho vridhyata pushnam stanum gotragnavarajo mrishavatuhu adhapahatanta dhaturdhishanme patrakaramadati adhavalihrito hridyam vate dharanati dhatra sanja grihe tadasya shivata sampadakam padakam vasaste kvavato guhasu ashanamapyakankshitam teghanam mam janisya ghanashanadarmaye cinte vivahe spriha mastri me dishagam padatrayamitam lokatrayi samameti kuktir divyavator nishamyata duras yambat tvaya sismaye Shriman Nisva Ivaisha Vamana Tanuho Pratyagrahit Gram Kratau Itcham Dugdhapayodhite Tavaparihasoktibhir Vriditaha Amshe narpita sannidhir dhrigupatau purvavatararjitam Tamenam pudarachvare sabhagavani nunam dadau
द्विजे बाहाकृते भृगुकुलपतेर् वज्रकल्पे कुठारे संग्रामेषु त्रियुगसखिते सन्निधानं भजन्त्याः क्रोधोन्मेष क्षपितविमत क्षोणिपश्रेणि लक्ष ग्रीवोत्थासृक् घुसृणमसृणम् गात्रमत्यर्थ शोणम् बिभ्राणे स्वधितिम् समिद्धरणतो मन्युप्रपोषक्षमम् लोके शास्त्र विचक्षणे नृपकुले ज्याकर्म संस्थाकरे भेजाते ननो दुर्घटार्थघटिनी त्वद्वीक्षणात् भार्गवे सामानाधिकरण्यम् अर्णवसुते ब्राह्मण्य राजन्यते पञ्चास्य त्वजुषा पुरा भगवता योऽसौ हिरण्यासुरः पञ्चत्वं गमितः स एव जननी स्पर्धाभिवृद्धाग्रहः भूत्वा तद्विगुणाननो जितजगत् भूयस्त्वदागोऽग्निना दग्धोऽहन्त चतुर्मुखस्त्रनिहतोऽपि एकाननस्य प्रभोः सप्ताश्वान्वय शालिना दशरथ प्राप् तोदयेनापि ते नेत्रापत्ति विवर्जितेन कमले मुक्तद्विपेन्द्रेण च निःसङ्ख्याश्वकुलो रथायुतयुतो निःसीम पत्तिच्छदः त्वद्द्रोहादगणेय कुञ्जरगणोऽपि अस्तो रणे रावणः रघुवर धृतशङ्का भङ्गदम्भेन लङ्का
आमिषभुगसुति सद्मा स्वादनैः कृष्णवर्त्मा अशुचिरिह भवत्या पावितो देवि सत्या सवहति शुचि संज्ञाम् तद्वदन्ति अन्यथाज्ञाः अखण्डं कोदण्डं प्रभुरदलयत् खण्डपरशोः अगृह्णात् रामस्य प्रसभमपि च कुण्ठपरशोः अबध्नादप्युग्नाम् निधिमथ दशग्रीवम् अवधीत् महाश्चर्याश्चर्याः त्वयि कृतधियोऽस्याम्ब सुकराः सङ्कल्पतः तव समीर सुते हि सीते शीतो बभूव दहनश्चिरमेधमानः मातर्जगद्भ्रम निवृत्तिकृते विशन्त्याम् शीतः कुतः स न भवेत् त्वयि देवि साक्षात् नीलाम्बरो हलधरो ननु हन्त भास्वती भूभेदनैकरसिकः शुभशाली वृत्तिः श्यामाचला भरत एष विवृद्धमोहो भोगी बभूव भुवनाम्ब तव प्रसादाति श्यामात्वमम्ब दयितश्च तवैव कृष्णो गाङ्गेययोगमुदितः स च रुक्मिणी त्वम् त्वं स्वादुवाक् स च युवा मधुरोदितश्रीः दाम्पत्यमेतत् अनुरूपम् अतो मिथो वाम् रामानुषङ्गविहृतौ रचिताभिलाषम् मातस्त्रिलोचनजितम् भवति मनोज्ञम् पित्रा समानगुणम् आत्मभुवम् प्रसूय पञ्चायुधम् कमपि रुक्मिणी लब्धहर्षा
गंभीर भावाहि कृतार्थ कृत संपन्न टीका श्रुति मंजु सूक्ति गीतेव कृष्णानन सौरभज्ञा ध्येयासि मातः शुभयोगभाजा घनमहा नवनीत सुधाश्रित व्रज विपत्ति हरा हरिवल्लभे प्रबल भद्र विकास विधायिनी त्वमयसे निज वल्लभ तुल्यताम् प्रायोध्यानजरीयसाम् सुमनसाम् मायातमश्चेदिनी त्वं काञ्ची मथुरावलग्न सरणिः शोभादवन्ती जगति संभोगैः स्वदत्तस्य देवि जलधेः उद्वीचिका शीकरैः स्वैरं द्वारवती पुरे विहरते अतृष्णाय कृष्णाय तैः म्लेच्छान् भयानक रवानपि मूर्च्छयित्वा निर्वापयिष्यति कलिं हरिरध्वरं च कल्की त्वमांसि परिपास्यति भूसुरांश्च पद्मे भवद्वचन पल्लवितानुकम्पः मलिनकलिकालेशैः शाखापरिक्षय दूषितैः अपगत सदा मोदैः अत्र सुहृत् यवनैर्वृते शमयितु मनाः शाखि ज्ञानिम् भविष्यति माधवः जलनिधिभुवा वृद्धिं लब्धा त्वया च महावनी वातव्रात इवावधूत कलिको मातर्महारण्यवती खड्गीतापसवत्
कृतार्थ जननः कल्कि मुदे देविते अम्लेच्छां स्वयमापनिष्यति महीं आन्ध्रीय जिह्वामिव स्वामी सश्रुति मार्गजान् इह जनान् कर्ताथ शब्दानिव मात्स्य ज्योतिषि मंदर क्षण परे अनंतोच्च हर्षावहे हर्यास्य स्पृशि चारुवर्णिनि कृताशेषाधिकोपक्रिये एन श्रीमुषि कामपाल विभवे कृष्णे कलिध्वंसने देवि त्वद्दयितावतारदशकम् ध्यायाम् म्यपांगे तव कृष्ण केशो दृगेशा झषतनु अधरो मंदरागम हि धत्ते सौकर्यम् दोष न्युरोजे किल मुख हरिता मध्यमात्ता वलिश्रीः रामाग्र्यत्वं नितंबः प्रथयति यमुतर्पहृत् रोमवल्ली धत्ते जङ्घाभिराम श्रियमिह कलिहृत् पादपद्मं तव श्रीः विदितगुणालङ्करणम् विशिष्टरचना विचक्षणप्रेक्षम् कविमिव कृतदशरूपकम् अरविन्दगृहे अभिनन्दसि मुकुन्दम् विदितगुणालङ्करणम् विशिष्टरचना विचक्षणप्रेक्षम् कविमिव कृतदशरूपकम् अरविन्दगृहेऽभि नन्दसि मुकुन्दम् इत्यात्रेय श्रीवेङ्कटाध्वरि विरचिते श्रीलक्ष्मीसहस्रे दशावतारस्तबकः एकविंशः सम्पूर्णः।